ग्राम देवताभ्यो नमः स्थान देवताभ्यो नमः वाणी हिरण्यगर्भाभ्यां नमः लक्ष्मीनारायणाभ्यां नमः एतत् कर्म प्रधान देव श्री लक्ष्मीनारायणाय नमो नमः ह्रीं सौमुखश्चैकदन्तश्च कपिलो गजकर्णक लंबोदरश्च विकटो विघ्ननाशो विनायक धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजानन द्वादशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सङ्कटेश्चैव विघ्नस्तस्य न जायते विनायकं गुरुर्भानु ब्रह्मा विष्णु महेश्वरान् सरस्वतीं प्रणम्यादौ सर्वकार्यार्थसिद्धयत मनની અંદર બોલી જવાનું સર્વકાર્યાર્થ સુસિદ્ધયત સ્થિર જલમાદાય ત્રણ વખત વિષ્ણવે નમઃ બોલી જવાનું તિથિર વિષ્ણુસ્તથા વારો નક્ષત્રમ વિષ્ણુરેવ ચ યોગશ્ચ કર્ણમ ચૈવ સર્વ વિષ્ણુમયં જગત ઓમ વિષ્ણુર્વિષ્ણુર્વિષ્ણુઃ श्रीमद्भगवतो महापुरुषस्य श्री विष्णुरज्ञा परवर्तमानस्य दिय ब्रह्मणो द्वितीये परार्धे श्री श्वेतवाराह कल्पे सप्तमे वैवस्मन्वन्तरे अष्टाविंशतितमे कलियुगे कलिप्रथम चरणे भूर्लोके भारतवर्षे भरतखण्डे जम्बूद्वीपे आर्यावर्तान्तर्गतः ब्रह्मावर्तेकदेशे सौराष्ट्रदेशान्तर्गतः बोटाद ग्राम मध्ये शनिदेव मंदिर तीर्थक्षेत्रान्तर्गतः दियदीने अत्राध्य महामंगल्य फलपद्मासोत्तमे मासे पुण्य पवित्रकारे फाल्गुन मासे शुद्धे कृष्ण पक्षे दशम्यायां तिथो वार श्रेष्ठः बृहस्पति गुरुवासरान्तर्गतः दियदीने मम यजमान पत्नीको अहम्